जय श्री श्रीकृष्ण श्रीमद्भगवद्गीता अध्ययनौ राजविद्या राजगुह्ययोग ॐ श्री परमात्मने नमः श्रीमद्भगवद्गीता अथ नवमोऽध्यायः श्रीभगवानुवाच इदं तु ते गुह्यतमं प्रवक्ष्याम्यूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्षसे

लक्षेण प्रकृतिः सूयते सचराचरम् हेतुना पिताहमस्य जगतो माता दाता पितामहः वेद्यं पवित्रमङ्काररुक्षामयजुरेव शति तदहं भक्त्य परतम अस्नामि प्रेतात्मनः यत् करोष्य दश्नाशी यत् च होशीददास्यत् यत् तपस्यसि कौन्तेय तत कृुरुश्वमदर्पणं शुभाशुभ काले मोक्षसे कर्म

क्तो मद्याजीमा नमस्कुरु मामे वैश्यसि युक्त्यैवम् आत्मानं मत्परायणः ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे राजविद्या राजगुह्ययोगो नाम नवमोऽध्यायः ॐ